अथ श्रीभूतनाथगीतासु चतुर्थोऽध्यायः। श्रीभगवानुवाच तत्त्वानि सन्ति नवतिरिक्ता षड्भिस्तनौ नृणां तेभ्योऽधिशुद्धं चित्तं वा सात्विकांशसमुद्भवान् मानुषं मानुषाणां तु कारणं बन्धमोक्षयोः या विकारमयी बुद्धिः रजस्तामससंयुता सा तिष्ठति सदा चित्ते तस्माद्दूषणमप्यहो चित्तस्य जायते राजन् अवधानयुतः शृणु। अभद्रकार्यं कर्तुं च न हीच्यति मनः प्रभो तदेव नोऽपि तत्कार्यं करोमि यदि किल्बिषं भविष्यतीति सञ्चिन्त्य तस्माच्चित्तं यदा तदा शाम्यत्यपि च तत्कर्तुं प्रेरयित्वा च शेमुषी निपातयति तच्चित्तं स्वकार्यार्थं तु किल्बिषे। तस्माच्चित्तस्य राजर्षे ह्यधोभागे च शेमुषीं यदि संस्थापयेत् कश्चित् स एव सुखभाक् पुमान्। चित्ताद् विघटनं बुद्धेः महतामपि दुर्घटं भवत्यपि च तत्सिद्धे सर्वसिद्धिर्भविष्यति। निश्चलत्वं चित्तस्य स्वभावात् अपि भूपते शेमुष्याश्च विकारेण चञ्चलत्वं च वर्तते। या विकारमयी पूर्ववासना सा तु तिष्ठति शेमुष्याम् इति सञ्चिन्त्य बुद्धिं भद्रतरां विभो कर्तुं कुर्वन्तु राजर्षे प्रयत्नं सर्वदा बुधाः। एवं चाद्वैतहृदयम् अज्ञात्वा केचिदप्यहो तत्त्वानि षण्णवत्वानि विविधानि च सद्वर युक्तियुक्तानि शास्त्राणि चोक्त्वा नृपकुलोत्तम कालं वृथा क्षिपन्त्येवं सत्यं विद्धि महामते। क्षीरे तु नीरवद्राजन् बुद्धिश्चित्ते तु वर्तते क्षीरं तु मानसं विद्धि शेमुषीं नीरमेव भो। नीराद्विघटितं क्षीरं क्लेशञ्चास्ति न संशयः तथाप्यग्नौ तु निक्षिप्य क्षीरं तोयेन मिश्रितं नाशयेत् यदि कीलालं सत्क्षीरं लभ्यते दृढम्। विना तदौषधेनापि नीरात् क्षीरं तु कश्चन विघटेद् यदि नीरं च क्षीरं चासत् भविष्यति। इन्धनं तु गुरोर्वाक्यं शास्त्रम् अग्निं च विद्धि भो। इन्धनेन विना राजन् कथमग्निर्ज्वलिष्यति। भाजनं चेशकारुण्यं ध्यानं विद्धि सदा गतिम् ईशकारुण्यपात्रेऽस्मिन् धीवनेन च संयुतम्। चित्तदुग्धं तु सम्पूर्य गुरुवाक्येन्धने नृप ध्यानाशुगेन शास्त्राग्निं ज्वलयेद् यदि सादरं संशोष्यतोऽयं निःशेषं सत्क्षीरं तु लभिष्यति। तथा तदा तु चित्तस्य परिशुद्धिर्भविष्यति। यस्तु ज्ञात्वा गुरोः शास्त्रं कृपया च ममानघ ध्यानं करोति मनसा समुक्तः संभविष्यति। किमस्ति तत्परं कार्यं मुक्त्यर्थं तु गवेषणम्। गुरुहीना तु या विद्या सा विद्या जारगर्भवत् भविष्यति न सन्देहः सत्यमेतन्मयेरितं। सूत उवाच भगवद्वचनं श्रुत्वा पश्चात् पप्रच्छतं नृप। राजोवाच भगवन् श्रोतुमिच्छामि सद्गुरोश्चापि लक्षणं केनोपायेन देवेश भक्तिर्भवति भो त्वयि। शास्त्रं किं वद भूतेश सर्वज्ञोऽसि यतो भवान्। श्रीभगवानुवाच यः पुमान् निःस्पृहः शान्तः शिष्यस्नेहेन संयुतः तत्त्वार्थवित् स राजर्षे सद्गुरुश्चाभिधीयते। यस्तु ज्ञात्वा तु संसारदुःखं तस्य निवर्तये सदा तु मामर्थयते स मे भक्तो भविष्यति।
अष्टराकरुबुध्वंसनोपायं विस्तरेण च यस्मिन् वदति ग्रन्थे तु शास्त्रग्रन्थः स उच्यते। गुरवो बहवः सन्ति शिष्याणां धनहारकाः दुर्लभो देशिको राजन् तेषां सन्तापहारकः। ये मां स्मरन्ति निष्कामभक्त्या तेषां च मानसे स्थित्वाहं गुरुरूपेण पररूपेण च प्रभो निर्गुणान् तान् करिष्यामि पुनर्जन्मानि भूतले न भविष्यन्ति तेषां च किं भूय श्रोतुमिच्छसि। तत्त्वसारस्तु भूमीश संक्षेपात् कथितो मया मत्सेवाया विधिं पश्चात् वदिष्यामि महामते। सूत उवाच विस्तरेणैव मुक्त्वा स भगवान् विरराम च ववन्दे तं मणिगणं भक्त्या च नृपतिस्तदा। इति श्रीब्रह्माण्डपुराणे श्रीभूतनाथ उपाख्याने श्रीभूतनाथगीतासु तत्त्वविज्ञानयोगो नाम 4. अध्यायः।